व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमृतवृषदैरंशविप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति पटले संबद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सर्वे सहृदयाः सज्जनाः अथ च संस्कृत शौर्यम् इति पटलस्य संस्थापकः व्यवस्थापकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। यस्तने तत्र भाष्य विचार परंपरायां तत्र एकः प्रश्नः भाष्यकारेण उपस्थापितः षष्ठी निर्दिष्टस्य इत्युच्यते क्लृप्तशिख इति प्लुतो न प्राप्नोति नह्यत्र ऋकारः षष्ठी निर्दिष्टः कस्तर्हि रेफा इत्यस्य विचारः सञ्जातः। तस्य उत्तरं भगवता भाष्यकारेण दत्तं ऋकारोऽपि यत्र षष्ठी निर्दिष्टः कथम् अभक्तिको निर्देशः कृप उ रः लः कृपो रोलः इति। एतस्य तात्पर्यं यद्यपि ह्यस्तने व्याख्यातं तथापि एका जिज्ञासा भवितुमर्हति यत् कृप उ रः लः इति विच्छेदे एतस्य सूत्रस्य अर्थः कः स्यात्। अत्रोच्यते कृपेः रेफस्य लः तदवयव ऋकारस्य च लकार घटितः आदेशः अर्थात लृ इति आदेशः स्यात्। एवं रूपेण कश्चन एतस्य अर्थः भवितुमर्हति। स्थान निर्देशः एव तादृश आदेश कल्पकः भवति। एतेन तत्र रेफस्य स्थाने लकारः ऋकारस्य स्थाने लृकारः इति आदेशः भवति। अतएव क्लृप्तशिखा इत्यत्रापि तथैव सिद्ध्यति इति तात्पर्यं तत्र सञ्जातम्। अत्र रोह इत्यत्र षष्ठी निर्देशः अविभक्तिकः निर्देशः इति भगवान् भाष्यकारः प्रदर्शितवान्। पुनः तत्र षष्ठी निर्दिष्टस्य विषये एव पुनः चिन्तनं वर्तते अथवा पुनरस्तु अविशेषेण अर्थात् षष्ठी निर्दिष्टस्य इति अपेक्षा तत्र न भवति। अत्र प्रश्नः भवति अथवा इति कथनस्य भाष्यकारस्य का आवश्यकता। तस्य कारणम् इदं वर्तते यत् स्थानिव सूत्रे यथा तत्र स्थानी आदेशः स्थानिनिष्ठ धर्म धर्मोद्देशिकं यत् कार्यं तल्लभते अत्रापि तथैव यः स्थानी सः तत्र तन्निष्ठः यः धर्मः तादृशं धर्म तत्र आदेशेऽपि भविष्यति तत्र अतिदेशः भविष्यति। एतस्य आश्रयणमत्र नास्ति। अत्र तु एकदेशविकृतमनन्यवत् इत्यस्य आश्रयणं वर्तते। तेन एकदेशविकारेऽपि तस्मिन् अवयविनि भिन्नबुद्ध्यभाव विधानमेव तत्र तस्य स्वरूपं वर्तते। अर्थात तादृशी प्रत्यभिज्ञा भवति यत् इयं व्यक्तिः भिन्ना न सा एव इति। यथा तत्र छिन्ने पुच्छे पिशुनि श्व एव इति बुद्धिर्भवति तथैव अत्रापि ऋकारस्य तत्र लृ इति श्रवणेपि तत्र रि बुद्धि भवति
तत्र दोषः नास्ति एवं रूपेण तत्र कश्चन तत्र विचारः सञ्जातः। अत्र पुनः उक्तं यदा षष्ठी निर्दिष्टस्य इत्यस्य ग्रहणं न स्वीक्रियते तर्हि राज्ञा क च राजकीयमल्लोपो नः इत्यत्र कथं भविष्यति। अर्थात राजकीयम् इत्यत्रापि अल्लोपो नः इति सूत्रेण एकदेशविकृतमनन्यवत् इति परिभाषया अत्र अनहकारस्य लोपः स्यात्, तेन राजकीयम् इति रूपं न सिद्ध्येत इति प्रश्नः। अस्मिन् विषये भाष्यकारः वदति नैष दोषः वक्ष्यत्येतत् श्वादीनां संप्रसारणे नकारान्त ग्रहणम् अनकारान्त प्रतिषेधार्थम्। श्वादीनाम् इत्युक्ते श्वयुव मघोनाम तद्धिते। अत्र त्रयः शब्दाः वर्तन्ते, श्वन शब्दः, मघवन शब्दः, युवन शब्दः। एते सर्वेपि शब्दाः नान्ताः सन्ति। तो श्वादीनां संप्रसारणे नकारांत ग्रहणं करणीयम्, अर्थात श्वन मघवन युवन एवं भूताः नकारान्ताः शब्दाः तत्र गृह्यन्ते। तेन कश्चन एवं भूतः शब्दः श्वयुव मघोना मध्ये यः नकारान्तः तस्मिन् समये नास्ति तस्य संप्रसारणार्थं ग्रहणं न स्यात् इति तत्र समाधानं वर्तते अनकारान्त प्रतिषेधार्थम्। तर्हि अत्र किं प्रयोजनं तस्य? भवतु नाम तत्र नकारान्तत्वं, नकारान्तानां तत्र ग्रहणं भवतु स्वयुव मघो नाम तदिति सूत्रे अत्र कथं नकारान्तस्य विषये चिन्तनं वर्तते? तदा उच्यते तत् प्रकृतम् उत्तरत्र अनुवर्तिष्यते, अर्थात तत्प्रकृतम् अर्थात तादृशमेव नकारांत ग्रहणं प्रकृतिसूत्रे अल्लोपो न इति सूत्रे तस्य अनुवर्तनं भवति। तेन अत्रापि नकारान्तस्यैव अन्नन्तस्य ग्रहणं भवति सर्वत्र। अत्र राजनशब्दः यद्यपि वर्तते तत्र एकदेशविकृतमनन्यवत् इति सूत्रेण तत्र राजत्वस्वरूपस्यापि कथञ्चित् ज्ञानं प्रत्यभिज्ञा आरोपो वा भवितुमर्हेत्, किन्तु नान्तत्वं कथम् आगच्छेत्? नान्तत्वं तस्य नास्ति। अस्माद्धेतोः अल्लोपो न इति सूत्रस्य तत्र प्रवृत्तिर्न भविष्यति। फलतः न कश्चन दोषः, अतः षष्ठी निर्दिष्टस्य इति कथनस्य आवश्यकता नास्ति इति तत्र समाधानमुक्तम्। पुनः अपरोपि आक्षेपः भवति, इह तर्हि क्लिप्तशिख अनृतः इति प्रतिषेधः प्राप्नोति। क्लिप्तशिख इत्यत्र गुरोरनितोऽनन्तापेकैकस्य प्राचाम् इति सूत्रेण प्लुत विधानं भवति। अत्र क्लृप्तशिख इति यथा पूर्वम् अस्माभिः उक्तम् आसीत् कार्यत्रयं विधीयते। किञ्च कार्यत्रयं? प्रथमं तु प्लुत विधानम्, अनन्तरं स एव प्लुतः उदात्तः भवति, यतो उदात्तस्यापि अनुवृत्तिरागच्छति। दूराद्धूते च दूरात् संबोधने वाक्यसटे प्लुतः स्यात् स च उदात्तः। अतः उदात्तत्वं सर्वे प्लुताः तत्तत्सूत्रैः विहिताः प्लुता अपि भवन्ति, तत्र उदात्ता अपि भवन्ति। अस्माद्धेतोः तेषाम् उदात्तत्वम् अपि सिद्ध्यति। अनन्तरम् अनचि च इति द्वित्वं भवति, इति कार्यत्रयप्रसङ्गः। किन्तु अत्र प्लुतविधानं न भवितुमर्हति। कथं? यतो हि यथा एकदेशविकृतमनन्यवत् इति परिभाषया
सर्वत्र लिर्तकस्य रिफिड इत्यस्य रिफिड इत्यस्य लिर्फिड इत्यस्य लिर्फिड इत्यस्य च ग्रहणं भवितुमर्हति। तथैव ऋकारेण लिप्त इत्यत्र ऋकारेण लृकारस्यापि ग्रहणं स्यात्। तेन अनृतः इति निषेधस्य प्रसक्तिः स्यात्। अर्थात यह गुरुमान् भवति सः ऋकारः न भवेत्। अत्र तु लृकारः ऋकारग्रहणे लृकारस्यापि ग्रहणात् इति कृत्वा अत्र अनृतः इति निषेधः प्राप्नुयात्। फलतः अत्र प्लुतविधानं न भवितुमर्हेत् इति आक्षेपः। तस्य समाधानं भाष्यकारः भिन्नरीत्या वदति। स कथयति, तत्र वार्तिककारः एकं वार्तिकं प्रस्तौति। अत्र रवत् प्रतिषेधाच्च, रवत् प्रतिषेधाच्च इत्यस्य किं तात्पर्यम्? तो रवत् प्रतिषेधाच्च इत्यस्य व्याख्यानं भगवान् भाष्यकारः करोति। रवत् प्रतिषेधाच्चैतसिद्ध्यं गुरोररवतः इति वक्ष्यामि। अर्थात गुरोरनितोऽनन्तप्येकैकस्य प्राचाम् इत्यस्मिन् स्थले गुरोररवतो अनन्तस्याप्येकैकस्य प्राचाम् इति सूत्रस्य स्वरूपं भवति। अत्र अरवतः इति लिखितं वर्तते। रवतः इत्यस्य किं तात्पर्यं? कैयटः एतस्य व्याख्यानं विददाति। रः अस्ति अस्य इति रवान्। अत्र भूमनिन्दा प्रशंसायाम् इति रीत्या नित्ययोगे मतु प्रत्ययः वर्तते। तेन ऋकारः एव रवान्। अत्र केवलं ऋकारः एव रवान् इति रूपेण गृह्यते, न तु वर्तकः इत्यादौ अकारः सः रवान् इत्यनेन न गृह्यते। न रवान् इति अरवान् एवं रूपेण तत्र नय समासः भवति। तो अत्र बहुव्रीहि कथं न क्रियते? त्रोच्यते नित्ययोग प्रतिपादनाय बहुव्रीहिर्नास्ति इति कैयटः व्याख्याति। यद्यपि उद्योतकारः इदं न स्वीकरोति। सः कथयति अवयादौ एव मत्वर्थः नानन्तरत्वात् इति, यतोहि अत्र वर्तका इत्यत्र यः तघटकः अकारः स रवान् न भवितुमर्हति मध्ये तकारस्य व्यवधानात्। फलतः अवयवत्वेनापि तत्र मत्वर्थः कर्तुं शक्यते। नित्ययोगे मतुविधानस्य आवश्यकता नास्ति इति रूपेण तत्र प्रतिपादयति उद्योतकारः। तर्हि कस्य मतं समीचीनं स्यात् एतस्मिन् विषये इत्यविचारणीयं भवति। वस्तुतः तत्र वर्तक इत्यत्र तादृशः दोषः न प्रतीयते इति कथनं वर्तते। यतोहि रेफः तत्र अव्यवहितः तत्र तस्मात् अव्यवहितः अकारः नास्ति रेफात् मध्ये तकारस्य व्यवधानात् वर्तक इत्यस्य वारणाय नित्ययोगे मतुविधानस्य आवश्यकता नास्ति इति यत् कथनं वर्तते नागेशस्य, तत्र एतस्य तात्पर्यं किम्? भवतु तत्र दोषः न स्यात्, किन्तु अत्र अस्माभिः लृकारस्य ग्रहणं करणीयं। तेन
यत्र रेफस्य नित्य योगः तस्यैव ग्रहणं स्यात् तादृशं स्वरूपं ऋकारस्य वर्तते तथैव लृकारस्य वर्तते। तो ऋकारस्यैव तत्र ग्रहणं स्यात्, लृकारस्य गृह्यते तो हि तत्र रवत्वं नास्ति लृकारे, अतः तत्र प्लुत विधानं भवितुमर्हति। एतदर्थमेव नित्ययोगे मतु विधानस्य कथनं वर्तते। तत्र कैयटस्य नागेशभट्टस्य केवलं तात्पर्यं वर्तक यत् उदाहरण प्रत्युदाहरणत्वेन दत्तं वर्तते तत् समीचीनं नास्ति, किमपि अन्यत् उदाहरणं दातव्यं। तदर्थं तत्र नित्ययोगे इत्यनुधावनम् उचितं नास्ति। तथापि ऋकारस्यैव ग्रहणं स्यात्, अन्यस्य ग्रहणं न स्यात्, एतदर्थं नित्ययोगे मतु विधानस्य आवश्यकता वर्तते एव। अतः कैयट कथनम् अनुचितं नास्ति इति वक्तुं शक्यते। अत्र पुनः शंका भवति, यदि अरवतः इत्युच्यते होत्रिऋकारः होत्रीकारः अत्र न प्राप्नोति, अर्थात् अत्र अरवतः इत्यत्र रभिन्नस्यैव ग्रहणं सर्वत्र स्यात्। होत्रिऋकारात्र ऋकारः रवान् वर्तते, तत्रापि अकसवर्णे दीर्घः इत्यस्य प्रवृत्तिर् न स्यात्, होत्रीकारः इति न सिद्ध्येत। अतः गुरोररवतः इत्यत्र अरवतः इति कथने तत्र दोषः वर्तते। तदा उच्यते गुरोररवतो ह्रस्वस्य इति वक्ष्यामि। गुरोररवतः ह्रस्वस्य वक्ष्यामि इत्यस्य किं तात्पर्यम्? अर्थात् रवत इत्यनेन यत्र ह्रस्वस्यैव ग्रहणं तस्यैव निषेधः। अतः ह्रस्वस्य अत्र प्लुत विधानं भवति, अतः रवतः इति प्लुतनि विषये निषेधः भवति, दीर्घ विषये निषेधः न भवति। केवलम् एतस्य तात्पर्यं वर्तते। इत्थं भगवता भाष्यकारेण अथ च कात्यायनेन एतस्मिन् ऋलृक् इति सूत्रे ऋकारस्य प्रत्याख्यानं कृतवन्तौ। अतएव भगवान भाष्यकारः कहते स एष सूत्रभेद ऋकारोपदेशः प्लुतात्यर्थः सन् प्रत्याख्यायते। अर्थात सूत्रभेदेन ऋकारोपदेशः यः वर्तते तस्य प्रत्याख्यानं भवितुमर्हति। यः एकमेव कार्यं प्लुतकार्यं दुर्वचनकार्यं स्वरविधानकार्यं तदपि सर्वं प्रत्याख्यायते। अत्र प्रथमः प्रत्याख्यानपक्षः भगवता भाष्यकारस्य कात्यायनस्य च वर्तते। एतस्य अनन्तरम् अनेकेषां सूत्राणां प्रत्याख्यान विषये चर्चा भविष्यति। प्रथमेव व्याख्याने भगवान् भाष्यकारः ऋकार प्रत्याख्यान माध्यमेन किं प्रतिपादयितुम् इच्छति इति विषये कश्चन विचारः अस्माभिः करणीयः। किं भाष्यकारः एतेषां वर्णानां पदानां सूत्राणां वा प्रत्याख्यानम् इच्छति वा, अथवा किंचित् तस्य अन्यत् प्रयोजनं वर्तते इति तावत् विचारः कश्चन भवति। अतएव भाष्यकारः कहते स एष सूत्रभेदेन ऋकारोपदेशः प्लुताद्यर्थः सन् प्रत्याख्यायते। सूत्रभेदेन इति लिखितं वर्तते। तात्पर्यं किं? यथा पाणिनेः अथ च महेश्वरस्य सूत्राणां पाठः वर्तते तदनुसारेण ऋकारोपदेशस्य अथवा अन्येषां सूत्राणां प्रत्याख्यानं न भवितुमर्हति।
अनेन प्रतीयते। तात्पर्यं किम्? तत्र लक्ष्यसिद्धये ये मार्गाः सन्ति, केचन लघवः मार्गाः, केचन तत्र दीर्घाः मार्गाः, लम्बायमानाः मार्गाः सन्ति। यद्यपि वैयाकरणनिकाये अर्धमात्रा लाघवेन पुत्रो समं मन्यन्ते वैयाकरणाः इति नियमेन तत्र कस्यचित् वर्णस्य चेत् उच्चारणादिकं विचारादिकं वा अस्माभिः तत्र न कर्तुं तत्र करणीयं न भवति चेत् तर्हि लाघवं भवति, तदस्माकं कृते तत्र शोभनं भवति इति विचारः वर्तते। तदरीत्या तत्र तादृशः विचारः भवति। अत्रापि सूत्रभेदादिकमादाय अनेकान् तर्कान् प्रदर्श्य लृकारोपदेशस्य प्रत्याख्यानं भाष्यकारेण वार्तिककारेण च विहितम्। अत्र विचारः भवति, यावान् भूयान् विचारः लृकारोपदेश विषये खंडन विषये संजातः तदपेक्षया लृकारोपदेशः एव उचितः वर्तते। अपि च सूत्रभेद विधानद्वारा कस्यापि खंडनम् उचितं नास्ति इत्यपि सूच्यते। अथ च उच्चारणापेक्षया विचार बाहुल्यमपि गौरववर्धकं भवति। केवलम् उच्चारण कृतम एव गौरवं, गौरवं विचार कृतम गौरवं, गौरवं नास्ति इति न वक्तुं शक्यते। अतः बहुत्र नागेशभट्टेन प्रतिपादितं यत् उच्चारण कृतम एव गौरवं, गौरवं भवति, न विचार कृतम इति काचन राजाज्ञा अस्ति इत्येव रूपेण प्रतिपादनं तत्र तत्र दृश्यते शेखरे। अतएव भाष्यकारोऽपि तथैव प्रतिपादयति। स एष सूत्रवेदन लिकारोपदेशः प्लुताद्यर्थः सन् प्रत्याख्यायते। तत्र कथयति, सैषा महतो वंशस्तंभा लट्वानुकृष्यते। अर्थात यथा कश्चन मांसाहारी तत्पक्षे लट्वा इत्यनेन कश्चन लघुः पक्षी भवति, तस्य प्रारहरणाय तत्र अतीव लम्बायमानः कश्चन वंशदण्डः तत्र गृह्यते, तेन तस्य तत्र तत्प्राप्तिः क्रियते। लघोः पक्षिणः मांसग्रहणाय एतावान् महान् प्रयासः भवति, किन्तु लाभः अतीव लघुः भवति। अथवा लट्वा इत्यनेन कश्चन फलविशेषः तस्य प्राप्तये लम्बायमानं वंशदण्डं गृहीत्वा तस्य त्रोटनं विधीयते, तेन बुभुक्षायापि किमपि तत्र शान्तिर्न भवितुमर्हति। तेन फलेन केवलं प्रयासः एव तथा लभ्यते। अतः अत्यल्पफल प्राप्तये महान् यः प्रयासः, अतीव श्रमः, सः उचितः न भवति।
चेत् अधिकः श्रमः क्रियते अधिकः लाभः भवेत्। अल्पेन श्रमेण अल्पः लाभः भवति चेत् तर्हि न काचन हानिः, किन्तु महता श्रमेण अल्पलाभः चेत् तर्हि हानिर्भवति इति कृत्वा तादृशः प्रयासः उचितः नास्ति इत्येव भगवान् भाष्यकारः प्रतिपादयति। सैषा महतो वंशस्तम्भा लट्वानुकृष्यते इति। तात्पर्यं किम्? यत् सर्वत्र प्रत्याख्यान विशेषा चर्चा वर्तते। अपि च भगवान् भाष्यकारः वृद्धिरादैच इति सूत्रे प्रतिपादितं प्रमाणभूत आचार्यो दर्भपवित्रपाणि शुचावकाशे प्राङ्मुख उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म तत्राशक्यं वर्णेनाप्यनर्थकेन भवितुं किं पुनर्यता सूत्रेण इति भगवता भाष्यकारेण कथितम्। अर्थात सूत्र रचना विषये पाणिनेः प्रवृत्तिः कथं भवति स्म, सः तत्र आचार्यः पाणिनिः कीदृशः प्रमाणभूतः। प्रमाणभूतः इति नाम अतीव शिष्टः। शिष्टस्य तत्र परिभाषा बहुत्र प्रतिपादिता। तत्र चरके पतञ्जलिः अपि प्रतिपादितवान्। तत्र अनुभवेन वस्तुतत्त्वस्य कार्त्स्नेन निश्चयवान् रागादिवशादपि नान्यथावादी यः सः शिष्टः एवं रूपेण। अन्यत्र तत्र सर्वत्रापि शिष्टस्य काचन परिभाषा कथिता वर्तते। अत्र भगवान् पाणिनिः अतीव शिष्टः प्रमाणभूतः, यतो हि सर्वाणि शास्त्राणि अधीत्य तेषां यत् मुख्यं तत्त्वं तत्तत्त्वं च परिज्ञाय अतीव पवित्रचरित्रः अतएव प्रमाणभूतः आचार्यः। दर्भपवित्रपाणि, दर्भपवित्रपाणि इत्यस्य दर्भेण निर्मितं यत् पवित्रं तदस्ति पाणौ अस्य इति दर्भपवित्रपाणि। अर्थात हस्तौ हस्ते तत्र दक्षिणहस्ते वामहस्ते वा तत्र पवित्रधारणं विधाय शुचावकाशे, शुचावकाशे नाम किम्? तो शुचावकाश इत्यस्य पवित्रावस्थायाम्, अत्यंत पवित्रावस्थायाम् एवं प्राङ्मुख उपविश्य, यतो हि यच्चिन्तनं तत्र सूक्ष्मं भवति तत् प्राङ्मुख उपविश्येव करणीयं महता प्रयत्नेन। अर्थात पूर्णतया शब्द विषये तादृश शब्द साधुत्व विषये विचार्य सूत्राणां निर्माणं भवति स्म भगवतः पाणिनेः। अतः महता प्रयत्नेन इत्युक्तं वर्तते सूत्राणि प्रणयति स्म इति भगवतः भाष्यकारस्य कथनं वर्तते। तत्र अशक्यं वर्णेनापि अनर्थकेन भवति। एक सूत्रस्थम् एकं वर्णमपि अनर्थकं नास्ति। सम्पूर्ण सूत्रस्य विषये अनर्थक कथनमेव अनर्थं वर्तते इति तात्पर्यम्। एतादृशी प्रतिज्ञा भगवता भाष्यकारस्य वर्तते। यदा एतादृशी प्रतिज्ञा भगवतः भाष्यकारस्य अस्ति तर्हि सूत्राणां प्रत्याख्यानं चेत् भगवान् भाष्यकारः विदधाति तर्हि वदतो व्याघातदोषः आगच्छति। यद्यपि अन्ये आचार्याः तस्य समाधानं वदन्ति यत् व्याकरणं वेदांगं वर्तते। यथा वेदानां पारायणे अदृष्टलाभः तथा वेदांग पारायणेपि अदृष्टलाभः। तात्पर्यं यैः सूत्रैः लक्ष्यं सिद्ध्यति
तेषां सूत्राणाम् अदृष्टं दृष्टं च प्रयोजनं वर्तते। येषां सूत्राणां लक्ष्यसिद्धिरूपं दृष्टं प्रयोजनं नास्ति तेषामपि पारायणे पुण्यजनकत्वात् अदृष्टं फलं वक्तुं शक्यते, सर्वथा अनर्थकं नास्ति इति नागेश प्रभृतिभिः प्रतिपादितम्। तत्समीचीनं नास्ति। कथं? संभवति दृष्टफलकत्वे अदृष्टफलकस्य अन्यायत्वात् इति नियमः भगवता भाष्यकारस्य वर्तते। चेत् दृष्टं फलं संभवं तर्हि अदृष्टस्य फलस्य परिकल्पना नैव करणीया। अनेन ज्ञायते कस्यचिदपि सूत्रस्थस्य वर्णस्य च प्रत्याख्यानं न भवितुमर्हति। तर्हि किम्? भगवान् भाष्यकारस्तु सूत्राणां प्रत्याख्याने भवति। अयं योगः न वक्तव्यः न करणीयः एवं रूपेण तस्य प्रत्याख्यानं तस्य भवति। तस्य किं तात्पर्यं? तस्य तात्पर्यम् इत्थं वर्तते यथा अत्र ऋलृक् इति सूत्रे भगवता भाष्यकारेण कथितं स च सूत्रभेदेन लृकारोपदेशा प्लुताद्यर्थः सन् प्रत्याख्यायते। यतो हि यानि यानि प्रत्याख्यानानि सन्ति सर्वेषां प्रत्याख्यानं सूत्राणां सूत्रादिभेदेन अथवा लौकिक प्रयोगेण लौकिक न्यायेन तत्खण्डनं भवति। तत्र लक्ष्यसिद्धिकाले यः कश्चन बालः यः सम्यक्तया विचारसरणिं नैव जानाति सः तत्र अन्यत् किमपि साधनम् आदाय लक्ष्यसिद्धौ न प्रवर्तेत। तस्य कृते तु तानि तानि सूत्राणि एव आवश्यकानि भवन्ति। यथा अणुदिसूत्रस्य प्रत्याख्यानं जातिपक्षमादाय भवति। भवतु नाम जातिपक्षमादाय ये विद्वांसः ते तस्य विषये सम्यक् जानन्तु नाम। किन्तु कश्चन यः अध्येता यः साम्प्रतं केवलम् अध्ययनं विदधाति स जातिपक्षं व्यक्तिपक्षम् आदाय तादृशं स्वरूपं तादृशं ज्ञानं तस्य न कर्तुम् अर्हति। तदर्थं तु अणुदिसवर्णस्य प्रत्यय इति सूत्रम् आवश्यकं भवति। एवमेव यथा न धातुलोप आर्धातुके सूत्र इति वर्तते। इदं सूत्रं तत्र गुणवृद्धेः गुणवृद्ध्यौ निषेधति। तत्र सम्यक्तया यः सामान्यः जनः तत्र अनया अन्यया रीत्या तस्य समाधानं न कर्तुम् अर्हति। किन्तु सूत्रेण साक्षात् तस्य लक्ष्यसिद्धिं कर्तुम् अर्हति। स्माद्धेतोः सर्वमपि प्रत्याख्यानं यद् वर्तते तत् केवलम् एतादृशो विचारः एतस्मिन् विषये भवितुमर्हति इति प्रदर्शन परं वर्तते। प्रत्याख्यानं तस्य तादृशं नास्ति इत्येव एतस्य जनस्य चिन्तनं वर्तते तस्मिन् विषये। अतएव भगवता भाष्यकारेण सैषा महतो वंशस्तंभा लट्वानुकृष्यते अनेन वाक्येन सूच्यते यत् सर्वेषां प्रत्याख्यानानाम् एतादृशेव स्थितिः वर्तते। महान्तं विचारं विधाय तस्य प्रत्याख्यानं सूत्रादिकस्य भवति चेत् तत् प्रत्याख्यानम् आदरणीयं नास्ति। प्रायः सर्वत्र इत्थमेव दृश्यते। केवलम् एकेनैव वाक्येन कस्यचिदपि सूत्रस्य
सूत्रस्थ वर्णस्य वा सूत्रस्थस्य पदस्य वा प्रत्याख्यानं न भवति। भूयान् विचारः तत्र प्रवर्तते, अनन्तरं तस्य प्रत्याख्यानम्। अतः प्रत्याख्यानं यत् वर्तते सर्वमपि प्रत्याख्यानम् अनेन वाक्येन सूच्यते। सैषा महतो वंशस्तम्मा लट्वानुकृष्यते। अर्थात भूयसा विचारेण यत् प्रत्याख्यान स्वरूपं तत् अकिंचित्करं वर्तते, तत् आदरणीयं नास्ति। यतो हि सूत्रादिभेदद्वारा तत् प्रत्याख्यानं चितं न भवति। एवं रूपेण प्रत्याख्यान विषये भगवता भाष्यकारस्य यत् चिन्तनं तदेव अत्र सम्यक्तया प्रतिपादितं भवति इति वक्तुं शक्यते। यद्यपि अन्येषु प्रत्याख्यातेषु सूत्रेषु विषये एवं भूता काचित् चर्चा नैव विहिता, अतः तेषां प्रत्याख्यानम् उचितमेव इति कश्चन वक्तुं शक्नोति। तदपि नोचितम्, यतोहि भगवतः भाष्यकारस्य इयं विचारपद्धति भवति, यस्य विषयस्य विशिष्टां चर्चां विदधाति भाष्यकारः, तस्य विषये पुनः चिन्तनं न विदधाति। यद्यपि यानि सामान्यानि उदाहरणानि पूर्वं प्रदत्तानि सन्ति तान्यपि अन्यत्र उदाह्रियन्ते इति तत्रस्ति। एवं रूपेण सर्वत्र प्रायः भवति एकमेव उदाहरणं वारद्वयं वारत्रयं वारचतुष्टयं वा तत्र तत्र दृष्टं वर्तते, किन्तु यः मुख्यः विचारः एकत्र सम्यक्तया कृतः वर्तते, अनन्तरं स एव विचारः पुनः तत्र प्रायः नैव तत्र क्रियते। तेनैव अस्माभिः इत्थं ज्ञातव्यं यत् भगवतः भाष्यकारस्य एतस्मिन् विषये अयं सिद्धान्तः वर्तते इति। एवं रूपेण प्रत्याख्यान विषये चर्चा भवति। प्रत्याख्यानं यद् वर्तते तत् केवलं भिन्नविचारपरमेव वर्तते। वस्तुतः सूत्राणां प्रत्याख्यानं नैव भवितुमर्हति इत्येव सिद्धान्तः इति अस्माकं विचारः। अग्रे अस्माभिः तत्र एओङ् अय्यौचि इति सूत्रविषये तत्र विचारः क्रियेत। ततः पूर्वं ऋलृक् इति सूत्रविषये कीदृशः विचारः भगवता भाष्यकारेण विहितः तस्य सिंहावलोकनं करणीयम्। वस्तुतः ऋलृक् इति सूत्रविषये ऋकारविषये किमपि चिन्तनं नास्ति, केवलं ऋकारविषये एव चिन्तनं भगवता भाष्यकारेण गृहीतं। यत् ऋकारोपदेशः किमर्थः भगवता भाष्यकारेण ऋकारोपदेशः यदृच्छाशक्तिजानुकरणप्लुताध्यर्थः इत्यस्य तत्र इति प्रयोजनं तत्र दत्तं। तस्मिन्नेव प्रसंगे तत्र चतुष्टय शब्दानां प्रवृत्तिः जातिशब्दः गुणशब्दः क्रियाशब्दः यदृच्छाशब्दः एव रूपेण प्रदर्शितं। तत्र प्रयोजनानपि दत्तानि। अनन्तरं यदिच्छाशब्दान् निराकृत्य केवलं त्रयीशब्दानां प्रवृत्तिः इति विषयम् आदाय अयं विचारः तत्र कृतः वर्तते। एतस्य अनन्तरं तत्र अनुकरणं शिष्टाशिष्टप्रतिषिद्धेसि यथा लौकिकवैदिकेसि इत्ययं विषयः विचारितः। अनन्तरम् अयं विचारः एकदेशस्य विकृतमनन्यवत् इत्यनेन तत्र कृतः वर्तते। फलतः अनन्तरं तत्र अनृतः निषेधेन क्लृप्तशिखा इति विषये तत्र गुरोरणितोऽनन्तापेकैकस्य प्राचाम् इति सूत्रस्य अप्रवृत्तिः दर्शिता, किन्तु तस्य समाधानवत् प्रतिषेधात् चैतन्येन विहितं। तेन
अत्र किमपि प्रयोजनं न भवति इति सूत्रादिभेदेन तस्य समाधानं कृतं। ऋकारोपदेशस्य प्रत्याख्यानं च विहितं, किन्तु प्रत्याख्यानं स्वयं भगवता भाष्यकारेण प्रत्याख्यातं यत् महता श्रमेण यत् किमपि प्रयोजनम् अत्यल्पं साध्यते तदपेक्षया तस्य अल्पस्य प्रयोजनस्य प्राप्तये यत् महद्भिः विचारैः यत् कस्यापि वर्णस्य सूत्रस्य प्रत्याख्यानं पदस्य प्रत्याख्यानं तत् उचितं नास्ति इति प्रतिपादनाय सैषा महतो वंशस्तम्भालत्वानुकृष्यते इत्यनेन समाहितम् इति एवं भूतः कश्चन विचारः सञ्जातः। तत्र एओङ् ऐ औच् इति सूत्रे अत्र विचारार्थं स्वीकृते वर्तेते। अयुण् ऋलृक् इति सूत्रद्वयस्य विचारः सञ्जातः। अयुण् विषये केवलं तत्र अकारस्य विवृतोपदेशे विषये चर्चा सञ्जाता। ऋलृक् इत्यत्र लिकारोपदेश विषये चर्चा सञ्जाता। एओङ् ऐऔच् इति सूत्रद्वयं कथम् अंगीकृतं भगवता भाष्यकारेण। एओङ् इति सूत्रस्य पृथक् विचारः स्यात्, ऐऔच् इति सूत्रस्य पृथक् विचारः स्यात्। तत्र सूत्रद्वयं कथं गृहीतं वर्तते भगवता भाष्यकारेण अत्र विचार्यते। वस्तुतः स्वरूपदृष्ट्या सूत्रद्वयस्य स्थितिः तुल्यैव वर्तते। अतः तुल्य विचार विषयाणां विचारोपि एकत्रैव क्रियते इति पद्धतिः वर्तते। अस्माद्धेतोः अनयोः सूत्रयोः एकत्रैव विचारः भगवता भाष्यकारेण कृतः वर्तते। अतएव प्रश्नोऽपि तादृशः भवति, जिज्ञासा भवति। इदं विचार्यते इमानि सन्ध्यक्षराणि तपराणि वा उपदिश्येरन् एत ओत ङ ऐत औत च इति अतपराणि वा यथा न्यासमिति। पूर्वम् एतेषां सन्ध्यक्षर इति संज्ञा कथम्? किं वा अत्र कश्चन सन्धिः वर्तते वा, अथवा ए ओ ऐ औ एषां वर्णानां पूर्णतया स्वात्यन्त्रं वर्तते वा? चेत् सन्धिरस्ति तर्हि तत्र किं स्वरूपं तस्य स्यात्? चेत् सन्धिर्नास्ति तर्हि सन्ध्यक्षरत्वेन एतेषां सम्बोधनं कथं वर्तते? इयमपि काचन जिज्ञासा भवत्सु मयि च भवति चेत् तत्रापि कश्चन विचारः करणीयः भवति। अत्र एतेषां सन्ध्यक्षर इति पदेन यत् ग्रहणं वर्तते तत्र टीकाकारैः उक्तं वर्तते एतेषां वर्णानां सन्ध्यक्षर इति संज्ञा प्राचीनैः स्वीकृता वर्तते। अस्माद्धेतोः सन्ध्यक्षर इति पदेन एतेषां ग्रहणं भगवता भाष्यकारेण विहितम्। अत्र यः विचारः प्रवर्तितः यत् इमानि सन्ध्यक्षराणि तपराणि वा उपदिश्येरन्
एत ओतंगा ऐत औत चा इति अतपराणि वा यथा न्यासम इति शंका कृता वर्तते। अत्र तपर विषय चिंतनं कथम पूर्वं संजातम इति विचारः करणीयः। यतो हि व्यक्तिपक्षेण व्यक्तिपक्षे तत्र तावत् अनुदित सवर्णस्य प्रत्ययः इति सूत्रद्वारा ए ओ ऐ औ इति वर्णाः स्वकीयान् सवर्णान् अपि उपस्थापयेयुः। जातिपक्षापि स्वतः एव तत्सवर्णानां ग्रहणं स्यात् तन्न भवेत्। केवलं येषाम् उच्चारणं यद् रूपेण वर्तते तेषामेव ग्रहणं स्यात्। एतदर्थम् अत्र तपरकरणम् आवश्यकम्। अतः तपरकरणम् अत्र करणीयम्। एत ओतंगा ऐत औत च इति। अतः अत्र तपरस्वरूपेण तपराणि एव एतेषाम् उपदेशः करणीयम्। अर्थात् एत ओतंग ऐत औत च इति रूपं स्यात्। किन्तु उपदेशः कीदृशः कृतः वर्तते? ए ओंग ऐ औच इति। तर्हि अयम् उपदेशः अतपर रूपः उचितः वर्तते। ए ओंग ऐ औच इति रूपः अथवा तपर संयुक्तः एत ओतंगा ऐत औत च इति इत्येवम् उपदेशः उचितः वर्तते। तपरयुक्तः किमत्र करणीयम् इति प्रश्नः। अत्रोच्यते कश्चात्र विशेषः। अर्थात भवतः यह प्रश्नः वर्तते या जिज्ञासा वर्तते किम अभिप्रायमादाय अत्र प्रवर्तते। येन अतपरोपदेशे का हानिः तपरोपदेशे को लाभः इति विषये जिज्ञासा वर्तते। अत्रोच्यते संध्यक्षरेषु तपरोपदेशश्चेत् तपरोच्चारणम् इति वार्तिकः वदति। अर्थात् संध्यक्षरेषु तपरोपदेशश्चेत् तपरोच्चारणं कर्तव्यम्। औच्चारणं तु अतपरं वर्तते, तपरोच्चारणं नास्ति। संध्यक्षरेषु तपरोपदेशश्चेत् तपरोच्चारणं करणीयम्। अत्र विचारद्वयं भवति। उपदेश पदार्थ विषये चिन्तनमस्ति किंचित्। प्रायः उपदेश शब्दः कैयटेन भावघयन्तः गृह्यते। नागेशभट्टेन च तत्र कर्णघयन्तः गृह्यते। अत्रापि तादृशः विचारः। कैयटः कथयति यद्यपि उपदेशः उच्चारणं तथापि तपरोपदेशे फलं चेदस्ति ततस्तपरोच्चारणं कर्तव्यम् इत्यर्थः। एवं रूपेण उपदेश शब्दस्य उच्चारणम् अर्थात् तत्र भावघयन्तः उपदेश शब्दः इति कथयति। अत्रैव नागेशभट्टः कथयति अत्र भावघयन्तः नास्ति अपितु संप्रदाने घञ् इति भावः। उपदिश्यते यस्मै इति उपदेशः। एवं रूपेण अत्र किन्तु संप्रदान तत्र घञ् प्रत्ययः संप्रदाने अर्थे तथा यद्यपि नास्ति तर्हि बाहुल्यकात् संप्रदाने विभवतुमर्हति इति रीत्या। किन्तु फलस्यैव करणत्वविवक्षया करणे घञ् इत्यन्ये वदति। फलस्यैव करणत्वेन विवक्षया भवति। अतः कर्मणि घञ् नास्ति अपितु करणे घञ् वर्तते। एवं रूपेण प्रतिपादयति। वस्तुतः अत्र संध्यक्षो तपरोपदेशस्य तपरोच्चारणं कर्तव्यं
तपरोपदेशश्चेत् तपरोपचारणं कर्तव्यम् इत्यत्र उपदेश शब्दस्य उच्चारणार्थपरकत्वं दृश्यते भगवता भाष्यकारस्य प्रयोगे। अतः भावघयन्तस्य शब्दस्य उपदेश शब्दस्य ग्रहणम् अत्र बहुत्वमर्हति इति प्रतीयते भाष्यशैल्या। अग्रे वर्तते तत्र अत्र तपरोच्चारणं न करणीयं। तपरोच्चारणे सति पुलुत्यादिषु अज विधि, पुलुत्यादिषु अजाश्रयो विधिर्न सिद्ध्यति। अर्थात यदा तपरकरणं क्रियते तर्हि अच संज्ञा केवलानाम् उपदिष्टानामेव स्यात्। यतो हि अयुण् ऋलृक् ए ओङ् अयौच एतेषु सूत्रेषु ये अकारादयः उपदिष्टाः वर्तन्ते ते उदात्ताः अननुनासिकाः आ इ उ ऋ लृ एते एकमात्रिकाः, ए ओ ऐ औ इति द्विमात्रिकाः उपदिष्टाः सन्ति। एते सर्वेपि उदात्ताः वर्तन्ते, एते सर्वेपि अननुनासिकाः वर्तन्ते। यथा उक्तम् आ इ उ ऋ लृ एते अत्र एकमात्रिकाः उपदिष्टाः, ए ओ ऐ इति द्विमात्रिकाः उपदिष्टाः। तेषामेव अचिति संज्ञा भवति अच प्रत्याहारेण, तेषामेव अस्त्वेन ग्रहणं भविष्यति। अर्थात आ इ उ ऋ लृ इत्यनेन दीर्घाणां प्लुतानाम् ए ओ ऐ औ एतैः प्लुतानां ग्रहणं न भविष्यति, तेषाम् अस्त्वमपि न सिद्ध्यति। अतः तत्रास्त्वाभावात् प्लुतादिकार्यं न स्यात्। प्लुतादिषु अजाश्रयो विधिर्न सिद्ध्यति इति तस्य तात्पर्यम्। आदि इति पदेन यस्य तत्र त्रिमात्रातः अधिका मात्रा वर्तते, चतस्राः मात्राः सन्ति, पञ्चवा मात्राः सन्ति, तेषामपि ग्रहणं न स्यात् इति तात्पर्यम्। यथा गोत्रात् गोत्र, गोत्रात् अत्र गोत्रात् नौत्रात्, तो गोत्रात् इत्यत्र प्लुत विधानं भवति, प्लुतं वर्तते। नौत्रात् तत्र मात्रा चतुष्टयं नौ इत्यत्र वर्तते। अत्र अजाश्रयः विधिः कः? अत्र अजाश्रयः भवति अनचच इत्यत्र द्वित्वम्। अत्र योत्रात् अत्र प्लुतं वर्तते, तो यो घटकः यः ओकारः सः पुल्तः, तस्य अस्त्वेन ग्रहणं न स्यात्। फलतः अनचच इति सूत्रेण त्रात् इत्यत्र यरः तकारस्य द्वित्वं न स्यात्। एवं नौत्रात् इत्यत्र नौ इत्यस्य औकारस्य तत्र चतस्राः मात्राः वर्तन्ते, तस्यापि ग्रहणम् अस्त्वेन स्यात्। अत्रापि त्रात् इति तकारस्य अनच इत्यनुसूत्रेण अत्र द्वित्वं न स्यात्। यतो हि अच उत्तरस्य यरः द्वे भवतः इति द्विवचनं न प्राप्नोति इति भाष्यकारः वदति। एवमेव प्रत्यङ्गैतिकायनः उदङ्गौपगवः, तो ऐतिकायनः इत्यत्र अय्या वर्तते, तत्र प्लुत विधानं वर्तते। गुरोरण्तानन्त गुरोरण्तोऽनन्तापेकैकस्य प्राचम्, अत्र प्लुत विधानं वर्तते। तत्रापि अस्त्वं न तत्र गृहीतः स्यात्, गृहीतं स्यात्। एवं औपगवः इत्यत्र औ या वर्तते तस्य चतस्राः मात्राः वर्तन्ते, तस्यापि अस्त्वेन ग्रहणं न स्यात्। अतः अत्रापि प्रत्यङ् ऐतिकायनः उदङ् औपगवः इत्यत्र अत्रापि गमो ह्रस्वात् अजिगमो नित्यम् इति सूत्रेण अत्र गुणविधानं न भवितुमर्हति। इत्थम् अत्र दोषः स्यात्। तस्य दोषस्य वारणाय अत्र
तपर्करणं न करणीयं येन समेषां ग्रहणं स्यात् इति तात्पर्यम् अत्र आयातम्। अग्रे तत्र भगवता भाष्यकारेण तत्र वार्तिककारेण पुनः एकं प्रयोजनं दत्तं वर्तते। प्लुतसंज्ञा च न सिद्ध्यति। ऐतिकाना औपगवः उकालो झ्रस्व इति सूत्रेण अस्य या संज्ञा भवति ह्रस्व दीर्घ प्लुत एकमात्रिकस्य ह्रस्व इति संज्ञा, द्विमात्रिकस्य दीर्घ इति संज्ञा, त्रिमात्रिकस्य प्लुत इति संज्ञा। तो कस्य एताः संज्ञाः भवन्ति? अचः। अस्त्वेन ऐ इत्यस्य ऐतिकानः इत्यत्र यस्य तिस्रः मात्राः सन्ति, औपगवः इत्यत्र औ यस्य चतस्रः मात्राः सन्ति, तेषां प्लुतसंज्ञैव न स्यात्। अस्तेन तेषां ग्रहणाभावः। तस्मात् हेतोः अत्र तपरकरणम् उचितं नास्ति। तपरकरणाभावे अत्र एवं भूताः दोषाः ये दत्ताः सन्ति ते दोषाः न भवन्ति। अतः तपररहितः यः पाठः ए ओङ् ऐ औच् इत्येव पाठः शोभनः एतस्यैव आश्रयं करणीयम्। अग्रे यतो हि भूयान् विचारः भविष्यति। अत्र तादृशः समयः तस्य विचारस्य नास्ति कृत्वा अत्र विरम्यते। जयतु संस्कृतं, जयतु भारतं। सर्वेभ्यो नमः।